आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु क्षेत्रे असति एकः धेनुः हम्मा हम्मा हो धेनुः असति वृषभः असति हम्मा हम्मा हो हम्मा अत्र हम्मा तत्र हम्मा हम्मा सर्वत्र आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु क्षेत्रे असति कृष्णमुषकः चू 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 क्षेत्रे असति कृष्णमुषकः चू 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 अत्र चू चू तत्र चू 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 सर्वत्र आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु क्षेत्रे असति श्वेतबिडालः म्याव् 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 क्षेत्रे असति श्वेतबिडालः म्याव् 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 अत्र म्याव् म्याव् तत्र म्याव् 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 सर्वत्र आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु क्षेत्रे असति एकः शुनकः भो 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 क्षेत्रे असति एकः शुनकः भो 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 अत्र भो भो तत्र भो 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 सर्वत्र आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु क्षेत्रे असति चपलः वानरः उप् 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 क्षेत्रे असति चपलः वानरः उप् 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 अत्र उप् उप् तत्र उप् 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 सर्वत्र आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु